प्रदाम् एकादशीं यस्तु श्रद्धा भक्ति समन्वितः व्रतं कुर्यात् सदा भक्त्या विष्णुलोकं स गच्छति। भक्त्या यः कुरुते व्रतं विष्णुर्नाम जपन्नरः तस्य पापानि नश्यन्ति विष्णुलोकं स गच्छति। पुत्रपौत्रादि सम्पत्तिं सन्तानसुखमुत्तमं लभते मानवो भक्त्या पुत्रदैकादशी व्रतात्। श्रीहरिं पूजयित्वा तु तुलसीदलसंयुतं दीपं प्रज्वाल्य भक्त्या च कीर्तनं कुरुते नरः। विष्णोः प्रसादमासाद्य दुःखशोकविवर्जितः कुटुम्बे सुखशान्तिश्च समृद्धिश्च प्रवर्धते। अज्ञानात् कृतपापानि ज्ञानतो वा कृतानि च एकादश्या प्रभावेन विनश्यन्ति न संशयः। उपवासं जपं ध्यानं विष्णोः पूजनमेव च यथाशक्ति प्रकुर्वेत श्रद्धा भक्ति समन्वितः। द्वादश्यां पारणं कृत्वा ब्राह्मणान् भोजयत् बुधः दीनानाथं स सन्तुष्येत् दत्त्वा दानानि शक्तितः। यस्य गेहे सदा भक्त्या विष्णुनाम प्रकीर्त्यते तत्र लक्ष्मीः स्थिरा नित्यं शान्तिश्चैव प्रवर्तते। सर्वकामप्रदायोषा सर्वपापप्रणाशिनी सर्वसौभाग्यदा निर्णां पुत्रदा शुभदायिनी।